अथ 250 सर्गः। धूम्राक्षम् प्रेक्ष्य निर्यान्तम् राक्षसम् भीमविक्रमम् विनेदुर्वानराः सर्वे प्रहृष्टा युद्धकाङ्क्षिणः। तेषाम् सुतुमुलम् युद्धम् सञ्जज्ञे कपिरक्षसा। अन्योन्यम् पादपैर्घोरैर्निघ्नताम् शूलमुद्गरैः राक्षसैर्वानराघोरा विनिकृत्ताः समन्ततः। वानरैराक्षसाश्चापि द्रुमैर्भूमि समीकृताः। राक्षसास्त्वभिसङ्क्रुद्धा वानरान् निशितैः शरैः विव्यधुर्घोरसङ्काशैः कङ्कपत्रैरजिह्मगैः। ते गदाभिश्च भीमाभिः पट्टिशैः कूटमुद्गरैः घोरैश्च परिघैश्चित्रैस्त्रिशूलैश्चापि संश्रितैः विदार्यमाणा रक्षोभिर्वानरास्ते महाबलाः। अमर्षजनितोद्धर्षाश्चक्रुः कर्माण्यभीतवत् शरनिर्भिन्नगात्रास्ते शूलनिर्भिन्नदेहिनः। जगृहुस्ते द्रुमांस्तत्र शिलाश्च हरियूथपाः। ते भीमवेगा हरयो नर्दमानास्ततस्ततः ममन्थो राक्षसान् वीरान्नामानि च बभाषिरे। तद्बभूवाद्भुतम् घोरम् युद्धम् वानररक्षसा। शिलाभिर्विविधाभिश्च बहुशाखैश्च पादपैः राक्षसामथिताः केचिद्वानरैर्जितकाशिभिः। प्रवेमूरुधिरम् केचिन्मुखैरुधिरभोजनाः। पार्श्वेषु दारिताः केचिद्राशीकृता द्रुमैः। शिलाभिश्चूर्णिताः केचिद्दन्तैर्विदारिताः। ध्वजैर्विमथितैर्भग्नैः खड्गैश्च विनिपातितैः। रथैर्विध्वंसितैः केचिद्व्यथिता रजनीचराः। गजेन्द्रैः पर्वताकारैः पर्वताग्रैर्वनौकसाम् मथितैर्वाजिभिः कीर्णम् सारोहैर्वसुधातलम्। वानरैर्भीमविक्रान्तैराप्लुत्योत्प्लुत्य वेगितैः। राक्षसाः करजैस्तीक्ष्णैर्मुखेषु विनिदारिताः। विषण्णवदना भूयो विप्रकीर्णशिरोरुहाः। मूढाः शोणितगन्धेन निपेतुर्धरणीतले। अन्ये तु परमक्रुद्धा राक्षसा भीमविक्रमाः। तलैरेवाभिधावन्ति वज्रस्पर्शसमैर्हरीन्। वानरैः पातयन्तस्ते वेगिता वेगवत्तरैः। मुष्टिभिश्चरणैर्दन्तैः पादपैश्चावपोथिताः। सैन्यम् त्वविद्रुतम् दृष्ट्वा धूम्राक्षो राक्षसर्षभः। रोषेण कदनम् चक्रे वानराणाम् युयुत्सताम्। प्रासैः प्रमथिताः केचिद्वानराः शोणितस्रवाः। मुद्गरैराहताः केचित्पतिता धरणीतले। परिघैर्मथिताः केचिद्भिन्दिपालैश्च दारिताः। पट्टिशैर्मथिताः केचिद्विह्वलन्तो गतासवः। केचिद्विनिहता भूमौ रुधिरार्द्रावनौकसः। केचिद्विद्राविता नष्टाः सङ्क्रुद्धैराक्षसैर्युधि। विभिन्नहृदयाः केचिदेकपार्श्वेन शायिताः। विदारितास्त्रिशूलैश्च केचिदान्त्रैर्विनिसृताः। तत्सु भीमम् महद्युद्धम् हरिराक्षससङ्कुलम्। प्रबभौ शस्त्रबहुलम् शिलापादपसङ्कुलम्। धनुर्ज्यातन्त्रिमधुरम् हिक्कातालसमन्वितम्। मन्दस्तनितगीतम् तद्युद्धगान्धर्वमाबभौ। धूम्राक्षस्तु धनुष्पाणिर्वाणरान् रणमूर्धनि। हसन् विद्रावयामास दिशस्ताञ्छलवृष्टिभिः। धूम्राक्षेणार्दितम् सैन्यम् व्यथितम् प्रेक्ष्य मारुतिः। अभ्यवर्तत सङ्क्रुद्धः प्रगृह्य विपुलाम् शिलाम्। क्रोधाद्विगुणताम् राक्षः पितुस्तुल्यपराक्रमः। शिलाम् ताम् पातयामास धूम्राक्षस्य रथम् प्रति। आपतन्तीम् शिलाम् दृष्ट्वा गदामुद्यम्य सम्भ्रमात्। रथादाप्लुत्य वेगेन वसुधायाम् व्यतिष्ठत। सा प्रमथ्य रथम् तस्य निपपात शिलाभुवि। सचक्रकूबरम् साश्वम् सध्वजम् सशरासनम्।
स भङ्क्त्वा तु रथम् तस्य हनूमान् मारुतात्मजः रक्षसाम् कदनम् चक्रे सस्कन्धविटपैर्द्रुमैः विभिन्नशिरसो भूत्वा राक्षसा रुधिरोक्षिताः द्रुमैः प्रमथिताश्चान्ये निपेतुर्धरणीतले विद्राव्य राक्षसम् सैन्यम् हनूमान् मारुतात्मजः गिरेः शिखरमादाय धूम्राक्षमभिदुद्रुवे तमापतन्तम् धूम्राक्षो गदामुद्यम्य वीर्यवान् विनर्दमानः सहसा हनूमन्तमभिद्रवत् तस्य क्रुद्धस्य रोषेण गदाम् ताम् बहुकण्टकाम् पातयामास धूम्राक्षो मस्तकेऽथ हनूमतः ताडितः सतया तत्र गदया भीमवेगया स कपिर्मारुतबलस्तम् प्रहारमचिन्तयन् धूम्राक्षस्य शिरो मध्ये गिरिशृङ्गमपातयत् स विस्फारित सर्वाङ्गो गिरिशृङ्गेण ताडितः पपात सहसा भूमौ विकीर्ण इव पर्वतः धूम्राक्षम् निहतम् दृष्ट्वा हतशेषा निशाचराः त्रस्ताः प्रविविशुर्लङ्काम् बध्यमानाः प्लवङ्गमैः स तु पवनसुतो निहत्य शत्रून् क्षतजवः सरितश्च संविकीर्य रिपुवधजनितः श्रमो महात्मा मुदमगमत्कपिभिः सुपूज्यमानः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 52 सर्गः।